बिल्वप्रवाल तुलसीधर मल्लिका विश्वां पूजयामि जगदीश्वर वासुदेव आरामपुष्पाणि मनस्तानि सुपल्लवानि सुवर्णपुष्पाणि मया कृतानि गृहाणि पादाब्ज निष्ट्यूत नदी प्रवाहः श्रीसमुञ्चितमव्ययं परमप्रकाशमगोचरं भेदवर्जितमप्रमेयमनन्तमाद्यमकल्मषं निर्मलं निगमान्तमद्वयमप्रतर्क्यमपोघोतकं प्रातरेव हि मानसान्तर्भावयेद्गुरुपादुकं स्थूलसूक्ष्मसकारणान्तरखेलनं परिपालनं विश्वतैजसप्राज्ञचेतसमन्तरात्मचिन्ताङ्गम् सर्वकारणमीश्वरं निकलान्तरालयमद्वयं प्रातरेव हि मानसान्तर्भावयेत् गुरुपादुकम् शरीरं स्वरूपं तथा वाकलब्धं यशश्चारुचित्रं धनं मेरुतुल्यं मनस्येन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं यस्य प्रसादादहमेव विष्णुः मय्येव सर्वं परिकल्पितं च इत्थं विजानामि सदात्मरूपं तस्याङ्घ्रियुग्मं प्रणतोऽस्मि नित्यं समर्पयामि तदनन्तरं शाङ्गं